हरिः ओम् नमः शिवाय। अयि भो छात्राः भवताम् इदानीम् अस्मिन् ज्योतिषगणितस्य सप्तम पत्रस्य यत् सत्रं वर्तते सत्रेऽस्मिन् सुस्वागतं वर्तते। अद्यतनीयः यः पाठः वर्तते षड्विंशः पाठः स वर्तते सूर्यग्रहणे परिलेखनिर्माणविधिः। वस्तुतः गृह्यते इति ग्रहणम् अर्थात ग्राहको यदा ग्राह्यं वस्तु गृह्णाति तदा ग्रहणं भवति इति अस्माकं ज्योतिष सिद्धांत ग्रंथे वस्तुतः सर्वेषां ग्रहाणां ग्रहणं भवत्येव, न केवलं रविचन्द्रयोः ग्रहणमेव स्वीकृतं वर्तते, परञ्च अस्माभिः प्रत्यक्षतया रविचन्द्रयोः ग्रहणम् एव दृश्यते। तस्य स्वरूपं तस्य स्थितिः च अस्माकं पुरस्तात् समागच्छति। अतस्मादेव कारणात् अस्माकं सिद्धान्तग्रन्थेषु रविचन्द्रयोर्ग्रहणम् एव मुख्यत्वेन प्रतिपादितं वर्तते। सूर्यग्रहणविषये भवन्तः सर्वेपि जानन्ति एव, परञ्च सूर्यग्रहणस्य परिलेख निर्माणं कथं कर्तुं शक्यते? यतोहि परिलेख निर्माणं विना कुतः तावत् स्पर्शो भवति, कुतश्च मोक्षो भवति, एतादृशानां विषयाणां ज्ञानम् अस्माभिः न कर्तुं शक्यते। परिलेखस्य तावत् व्याख्यानं किं भवति? प्रतिकृते लेखनमिव परिलेखनम्, अर्थात् यस्य स्वरूपम् आकाशे यादृशं भवति तथैव भूमौ स्वकीय पृष्ठे वा एतस्य उपस्थापनं सारल्येन अस्माभिः क्रियते, येन छात्रा अवगन्तुं समर्था भवेयुः इति कृत्वा सूर्यग्रहणे परिलेख निर्माण विधि अद्यतनीय पाठः वर्तते। अयि भो मित्राणि, प्रत्येकस्यापि पाठस्य कानिचित् उद्देश्यानि भवन्ति। अस्यापि पाठस्य निम्नलिखितानि उद्देश्यानि सन्ति यथा भवतां दृश्यते। तत्र सूर्यग्रहणे परिलेखोपकरणस्वरूपं सारल्येन ज्ञातुं दक्षः भविष्यति, अर्थात् परिलेखस्य केन प्रकारेण स्वरूपम् अस्माकं ग्रन्थे प्रतिपादितं वर्तते। एवमेव सूर्यग्रहणे परिलेख निर्माणे इति कर्तव्यता स्वरूपं चापि ज्ञाने निपुणः भविष्यति। एवमेव सूर्यग्रहणे परिलेख निर्माण विधिश्च ज्ञाने पटवः भविष्यन्ति। एतादृशं तावत् उद्देश्यं वर्तते पाठस्यास्य। पाठेऽस्मिन् प्रथमतः परिलेख स्वरूपं तथा च तस्य निर्माणे प्रयुक्तोपकरणानां विवरणं प्रकृतग्रन्थानुसारेण अत्र दत्तमस्ति। तदनन्तरं सूर्यग्रहणे तस्य निर्माणे इति कर्तव्यता विवरणं यथा केतकी ग्रन्थे प्रतिपादितं वर्तते तथैव अत्रापि दृश्यते। एवमेव अग्रिमे प्रकरणे तावत् सूर्यग्रहणस्य स्पर्श मोक्षयोः उन्मीलनयोः कालयोः प्रतिदर्श चित्रं निर्माण विधिश्च ग्रन्थे येन प्रकारेण प्रतिपादितं वर्तते तथैव अत्र समुपलभ्यते। पाठे च समासरूपेण सारांशिकापि वर्तते, येन प्रश्नोत्तरमाध्यमेन एतादृशानां समेषां विषयाणां ज्ञानमपि अस्माभिः कर्तुं शक्यते। बहूनि पारिभाषिकपदानि अपि वर्तन्ते, येषां साहाय्यं सम्प्राप्य अस्माभिः पाठस्यास्य वैशिष्ट्यम् अधिगन्तुं समर्थो भवितुं शक्नोति, अस्माभिः भवितुं शक्यते वा। अस्य यदि विचारः क्रियते तर्हि पश्यन्तु, परिलेखो नाम ग्रहणस्य तस्योपकरण साहाय्येन निर्मितं दृश्यमान घटनाक्रमस्य मानचित्रं वर्तते। ग्रहणभङ्गी, ग्रहणछेदकः, ग्रहणालेख इति परिलेखस्य शब्दस्य पर्यायभूतः भवतीति। यथा आकाशे ग्रहणं भवेत् तथैव रुचिरे शुभ्रपत्रे दृष्टान्तरूपस्य अङ्कनं सरबलनयोः रविचन्द्रयोः बिम्बमानस्य अङ्गुलयोः मानाधार प्रमाणेन अत्रैव वर्णनम् उपलभ्यते। गणितागत ग्रहणस्य मानम् आकाशे कीदृशं वर्तते, कथं च एतस्य
तावत् प्रयोजनम् एतस्य स्वरूपम् एतादृशानां विषयाणां स्वरूप ज्ञान कथम् अस्माभिः भीतौ भूमौ वा कर्तुं शक्यते इत्यस्य ईयताकरणार्थं परिलेखोनां ग्रहणमानचित्रं निर्मीयते दैवज्ञैः गणितज्ञैश्च परिलेखेन तदनुरूपानुभवेन च ज्योतिर्विद्भिः नृपः जनाश्च तोष्यन्ते चमत्क्रियन्ते च यथा अस्माकं भास्कर प्रमुखैः सदुपयोगी जने सश्चमत्कृतिः ग्रहणमिन्द्वनयोः कथयाम्यतः एवं सिद्धांत शिरोमणौ प्रतिपादितं वर्तते। आचार्येण तावत् श्रीपतिभट्टः तावत् वदति प्रसंगेऽस्मिन् यत् सुतन्त्रज्ञो राज्ञः सदसि विदुषां दर्शयति यः सुधांशुस्पर्धी स्यात् धवलयति कृत्या स्फुटतरम्। एतादृशं साहित्य संयुक्तं वर्णनम् आचार्य श्रीपतिना प्रतिपादितम् अस्ति। तत्र अत्र यदि सूर्यग्रहणं मानचित्रस्य निर्माणार्थं सर्वप्रथमं तत् साधकानि अर्थात् साधकभूतानि कानि मूलाङ्कानि ग्रहण परिलेखस्य निर्माणोपकरणानि वस्तूनि एकस्थाने सर्वतो भावेन संस्थाप्यन्ते तदनन्तरम् एव शुभ्रपत्रे एतस्य निर्माणम् अस्माभिः क्रियन्ते। मानचित्रमूलाङ्काः कथं सन्ति पश्यन्तु। तावत् प्रथमसङ्ख्याके तरसान्तकालः, द्वितीयसङ्ख्याके तत्र चन्द्रदिनगतिः एवं रविदिनगतिः, रविचन्द्रयोः षडसु घटिषु अन्तरम् एवमेव स्फुटबलनाङ्घ्रिः एवमेव रविचन्द्रयोः एकैव स्थिति कुत्र भवति इति ज्ञायते। एवमेव सरघटिगतिः दर्शान्ते स्फुटचन्द्रसरः प्रथमघट्यन्तरे चन्द्रसरः तत्र ग्रहणे यद् प्रतिपादितं ग्रासमानं तस्य स्वरूपं कथं भवति इति। एवमेव अन्तिम घट्यन्तरे चन्द्रसरस्य स्थितिः कीदृशी वर्तते। एवं रविबिम्बमानार्थं किं भवति, मानैक्यखण्डं किं भवति, चन्द्रबिम्बमानार्थं कथं भवति, तथा चन्द्रघटी गति कथम्। एतेषां सर्वेषां विषयाणां ज्ञानं महत्वपूर्णं वर्तते ग्रहण परिलेखस्य निर्माणे। यदि एतादृश विषय ज्ञानं अस्माभिः न कर्तुं शक्यते तदा कस्यापि ग्रहणस्य परिलेख निर्माणम् अस्माभिः न कर्तुं शक्यते। परिलेखस्य उपकरणभूतानि एतादृशानि बहूनि तत्त्वानि सन्ति येषां साहाय्यं प्राप्य सुलभेन सौलभ्यरीत्या अस्माभिः एतस्य निर्माणं कर्तुं शक्यते। परिलेख निर्माणात् पूर्वं तावत् स्पर्श मोक्ष दिग्ज्ञानं प्रतिपादितं वर्तते। यतोहि यदि स्पर्श मोक्षयोः दिग्ज्ञानम् अस्माभिः न क्रियते चेत् तस्य परिलेख निर्माणस्य संरचना सम्यक्तया अस्माभिः न कर्तुं शक्यते। तत्र उक्तं यत् मध्याच्छन्नांसाङ्घ्रिभिः इत्यादिना ग्रहण मध्यात् रविबिम्ब प्रान्ते ग्रांसाङ्घ्रिभिः तावत् प्राक् पश्चात् स्पर्श मोक्ष स्थान दर्शक चिह्ने दत्वा तथा च खग्रासाङ्घ्रिभिः खग्रास स्थानात् प्राक् पश्चात् चिह्ने दत्वा स्पर्श मोक्षौ सम्मिलन उन्मीलनौ च प्रदर्शयेत्। तत्र चन्द्रगति बाहुल्यात् तथा च उभावपि पूर्वदिग्गतिशालित्वात् सूर्यग्रहणे स्वकक्षायां भ्रमश्चन्द्र एव रविबिम्बम् आच्छादयति। अतः रविग्रहण काले बिम्बस्य पश्चिम भागे स्पर्शः उन्मीलनं च पूर्वभागे तस्य किं भवति मोक्षः सम्मीलनं च भवति। ततश्चन्द्र एव पूर्वगत्या गच्छन् सूर्यबिम्बं पश्चिमतो समाच्छादयति पूर्वतश्च मोचयति यतः ततः पश्चिमतो स्पर्शः प्राक्तः तावत् मोक्षश्च भवति। यथा भास्कराचार्येण सम्यक्तया तावत् प्रतिपादितं पश्यन्तु। तावत् पश्चात् भागात् जलवद्दधः संस्थितो भित्तिचन्द्रो भानोर्बिम्बं स्फुरदसितया छादयत्यात्ममूर्त्या
पश्चात स्पर्शो हरिदिशि ततो मुक्तिरस्यात एव क्वापि छन्नः क्वचिदपि हितो नैष कक्षान्तरत्वात् क्वापि छन्नः भवति क्वचित् हितोऽपि भवति। कथं कारणभूतं किं भवति तत्र कक्षान्तरत्वात्। तत्र एतादृशी तावत् एतादृशं मनोरमं वर्णनं तावत् आचार्य भास्करेण प्रतिपादितं। कुतः स्पर्शो भवति कुतश्च मोक्षो भवति, कीदृशं स्वरूपं कुत्र क्षणत्वं दृश्यते कुत्र च हितत्वं दृश्यते, कारणं किं भवति कक्षान्तरत्वात् इति पश्यन्तु। एवं वदता भास्करेण तिथ्यन्ते चेत् ग्रह उडुपतेः किं न भानस्तदानीम् इत्यादिना तत्र प्रतिपादितं वर्तते। स तु सम्यक्तया इव मन्ये तावत्स्माभिः अनुभूयते। एतत् सर्वमपि चन्द्रग्रहणस्य परिलेख प्रकरणे सविस्तरेण भास्करेण तत्र दत्तमस्ति। यदि इति कर्तव्यता प्रदर्श्यते अर्थात परिलेख निर्माणार्थं स्फुटबलनाङ्घ्रयः ग्रासाङ्घ्रयश्च आनीयन्ते तत्र कीदृशं स्वरूपं गणितीयं भवति पश्यन्तु तावत् सत्रिभसायन रविः अस्माद् आयनबलनस्य आनयनं क्रियते दिनार्धं च तत्र कीदृशं नतं भवति पूर्वनतं पश्चिमनतं वा अस्माद् विषय लब्ध ग्रहादित इत्यनेन साधितम् आक्षबलं कीदृशं भवति आक्ष आयनयोः वशात् स्फुटबलं कीदृशं भवति अनेन प्रकारेण स्फुटबलनाङ्घ्रयः साध्यन्ते। एवमेव तस्मिन् ग्रहणे ग्रासः कीदृशः भवति तथा च मानैक्यार्थेन तावत् ग्रासाङ्घ्रयः यद् गृह्यते मूलत्वात् यथा रीति अस्माकं ग्रन्थे प्रतिपादिता वर्तते तया एव रीत्या यद्यपि यस्य अत्र ग्रह गणितस्य आवश्यकता न वर्तते परन्तु तस्य एकत्रीकरणम् आवश्यकं भवति। यतोहि एतं विना तावत् एतस्य परिलाख निर्माणम् अस्माभिः सारल्येन न कर्तुं शक्यते। अतोऽस्मादेव कारणात् तत्र तादृशं गणितं भवतां सौलभ्यार्थं मया प्रदर्शितम् अस्ति। यदि एतस्य पूर्वोक्त गणितस्य सारम् अत्र उपस्थाप्यते चेत् पश्यन्तु स्वरूपं कीदृशं भवति। सके तत्र 1.819 परिमिति सके सूर्यग्रहणस्य स्वरूपं दृश्यते। पौष मासस्य कृष्ण अमायां शनिवासरे तावत् नागपुरे नामके स्थाने सूर्योदयात् स्पर्शादीनां कालस्य निश्चयः कृतः यथा गणितागतः स्पर्शघट्यादिकं मध्यघट्यादिकं मोक्षघट्यादिकं एवमेव परम ग्रासः अंगुलात्मकः खग्रासः मर्दावधि ग्रासाङ्घ्रयश्च स्फुटबलनाङ्घ्रयश्च प्रतिपादितं वर्तते। अत्र यदि परिलेख साधनार्थं प्रथमतः रविचन्द्रबिम्ब कलामानयोः तथा सरबलनानाञ्च कलामानयोः प्रमाणानाम् अंगुलमाने परिणामन विधिः सिद्धान्त शिरोमणौ यथा उक्तं तथैव अत्र भवतां समक्षम् उपस्थाप्यते। तत्र उक्तम् अंगुल लिप्तार्थं यथा ग्रन्थकारेण त्रिज्यो धृतस्तत् समयुक्त शंकुः सार्धद्वियुक्तोऽंगुल लिप्तिकास्यो। अस्य यदि व्याख्या क्रियते अस्य व्याख्यानं वा क्रियते चेत् कीदृशं स्वरूपं भवति अर्थात् तत्संयुक्त अर्थात् तन्मध्य ग्रहण कालोत्पन्नः शंकुः अर्थात् यथा शंकुः संसाधनं त्रिप्रश्नाधिकारे प्रतिपादितं वर्तते मध्य शंकुः समशंकुः इत्यादि एतादृशानां बहूनां शंकूनां बहूनां विषयाणां संसाधनं तत्र त्रिप्रश्नाधिकारे प्रतिपादितं वर्तते। तया एव रीत्या अत्र शंकुः साध्यः। तत्र किं भवति ततो शंकुः त्रिज्यो धृतः अर्थात् त्रिज्यया भक्तः एवं यत् फलं भवति स सार्धद्वियुक्तो अर्थात् सार्धद्वयेन योज्यः तदा अंगुललिप्तिकाः मानकला किं कस्मिन् माने भवति अंगुलात्मक माने संजायते। एवं यदि उत्पत्ति अस्य विचार्यते चेत् किं भवति अत्र गगन मध्यस्थं जडग्रह बिंबं तत् किंचित् सूक्ष्मं दृश्यते। अथ किं भवति उदये क्षितिजस्थं विशालमिव प्रतिभाति
तत्सूक्ष्मत्वं विशालत्वं च उपलब्धिया अस्माभिः कल्प्यते शास्त्रेषु कल्पितमपि वर्तते। तच्च गगन मध्ये सार्धत्रय कलात्मकं वर्तते। यदि उदये सार्धद्विकलम् अंगुलं प्रकल्पितं वर्तते अवान्तरे अनुपातेन यदि अस्माभिः संसाध्यते चेत् किं भवति? यदि त्रिज्या तुल्ये शङ्कौ अंगुललिप्तान्तरं रूपतुल्यं लभ्यते चेद इष्टेन किमिति फलं सार्धद्वियुक्तम् अंगुललिप्तिका स्युः इति निष्पद्यते। यथा उदाहरणं स्वरूपं भवतां पुरस्तात् मया उपस्थाप्यते पश्यन्तु। अत्र ग्रहणस्य मध्यकाले सायं सूर्यः तावत् अंशात्मकः वर्णितः वर्तते। ग्रहणस्य मध्यकालः घट्यात्मकः, दिनार्ध घट्यात्मकं मानं नतकालः। यदि क्रांति साध्या यथा प्रश्नोक्तरीत्या प्रतिपादिता वर्तते तद् दक्षिणाक्रांति एतस्य ज्या कोज्या तथा च अक्षज्या अक्षांशवशात् तावत् एतस्य मानं संसाध्यते उन्नतांशः अथवा नतांशः वा कीदृशं वर्तते तद्वशात् शङ्कु प्रमाणं किं भवति तर्हि त्रिज्या मध्यकाले मध्यशङ्कुः अयं त्रिज्यया भाजिति सति यत् फलम् अंगुलात्मकं वर्तते स तु सार्धद्वियुक्ते सति आसन्नतया सार्धसपादत्रय सन्निधौ एव ग्रहण मध्यकालीना अंगुललिप्तिकाः स्युः। इदानीं बलनादीनाम् अंगुलीकरणं तावत् प्रोच्यते। बलं यद् प्रतिपादितं वर्तते आक्ष्बलं अयन बलनं वा तस्य अंगुलीकरणार्थं किं किं करणं किं किं कर्तव्यम् इति कथं अस्माभिः एतस्य अनेनं वा कर्तुं शक्यते तत्र प्रतिपादितं वर्तते यत् आभिर्विभक्ता बलनेषु बिम्बं दुश्छन्न लिप्ताश्चुरथांगुलानि सरा यथा सा ग्रहणे खरांशो चंद्रग्रहे व्यस्त दिशोस्तु वेद्याः। अर्थात खरांश नाम पदस्य सूर्य चंद्रग्रहे अर्थात चंद्रग्रहणे व्यस्त दिशा अर्थात विपरीत रीत्या अस्माभिः एतस्य ज्ञानं कर्तव्य अर्थात वेद्या इति भावः। अत्र पश्यन्तु एतस्य व्याख्यानं कथं भवति एतस्य व्याख्या वा कथं भवति। अर्थात ग्रहण मध्यकालीना अंगुललिप्ताभिः क्रमेण बलनम् ईशु अर्थात सरेण छन्नस्य भुजकलाः भक्ता सन्तः तेषाम् अंगुलमानानि स्युः। खरांशो सूर्यस्य ग्रहणे एवं चंद्रग्रहे अर्थात चंद्रग्रहणे तु व्यस्त दिशो ज्ञातव्यः। एतस्य उदाहरणं भवतां पुरस्तात् उपस्थाप्यते। तत्र बलनं सार्धासन्नं वर्तते। सरः तत्र 0.1 परिमितमेव वर्तते। छन्न भुजकला मानम अपि वर्तते। रविबिंबम चंद्रबिंबम ग्रहण मध्यकालीना अंगुललिप्ता अपि वर्तते। एवमेव यदि सर छन्न भुजकलादि मानेन रविबिंबम चंद्रबिंबम च अवलंब्य यदि एतस्य गणना क्रियते चेत् किं भवति? मर्दकालस्य दृश्य दर्शना कालस्य च धनर्ण संस्कारेण सम्मीलन उन्मीलन कालौ भवतः एवं कला विकलात्मक मर्द स्थिति खंड काभ्यामपि ऊर्ध्वोक्त अंगुल लिप्तिकया विभज्य परिलेखार्थं मर्द स्थिति खंडस्य अंगुल मानव वेदितव्य। अर्थात मर्द खंडस्य स्थिति खंडस्य अर्थात यथा स्थित्यर्थं विमर्दार्थं च अस्माभिः संसाध्यते तद्वशादेव अस्य खंडस्य मानम् अपि अंगुलात्मकम् अत्र ज्ञातव्यम्। यतोहि अंगुलात्मक मानस्यैव व्यवहारौ अस्माभिः परिलेखे कर्तुं शक्यते। तत्र कलादिकं चिह्नं न भवति। अस्माभिः अंगुलात्मकं मानम् एव कलात्मकं माने परिणम्यते अथवा यत् कलात्मकं मानं भवते ततोपि अंगुलात्मकं मानं परिणामनं कृत्वा तावत् आलेखेऽस्मिन् परिलेखेऽस्मिन् वा एतस्य संस्कार विशेषो करणीयः अस्माभिः क्रियते। इदानीं सूर्यग्रहणालेखं तावत् सूर्यग्रहणस्य आलेखे यद् सूर्यग्रहणस्य भङ्गी स्वरूपं प्रतिपादितं वर्तते तदुपस्थापयामि। रेखायां प्राक्परायां तरणि तनुदलैर्नैकवृत्तं लिखित्वा
तन्मध्यात् प्राक् परस्यां रविशसि विवराणेनैकलम्बितानि तेभ्यो जाम्योत्तरस्यां नतियुतसरशिरसाणि दत्त्वाखिलानि सन्धान्यान्यां सुरेखां कुरु कुटिलपथः स्यादसौ शीतरश्मिः भानोर्मध्याद्रविन्दोस्तनुयुति दलिते नान्यवृत्तं विदध्यात् तद्वृत्तं चन्द्रमार्गः प्रविशति च यदा अपैति तत्काल एव। अनेन प्रकारेण स्पर्शो मोक्षो भवेताम् अभिमत समय स्थानतश्चन्द्रबिम्बाद् धेनोत्पन्नं सुवृत्तं तरणितनुगतं ग्रास इष्टे क्षणेव। एतस्य यदि अर्थस्माभिः ज्ञायते यत् कीदृशमस्य स्वरूपं भवति। वस्तुतः एकस्मिन् शुभ्रपात्रे तावत् पूर्वापरातायां रेखायां मध्ये एकं बिन्दुं कृत्वा तन्मध्यस्थबिन्दुतः रविबिम्ब कलामानार्थेन एकं वृत्तं लिखित्वा तत्र पूर्वापरातायां रेखायां तावत् लम्बन संस्कारयुक्तानि एकैक घटिका संभवानि रविचन्द्रयोः स्फुटान्तराणि अंकयेत्। एवं किं भवति तावत् अंकिते सति किं भवति अंकितेभ्यो चिह्नेभ्यो जाम्योत्तरस्यां नाम दक्षिणोत्तर दिशि अखिलानि अर्थात नति संस्कार युतानि चंद्राग्राणि दत्वा शीर्षाद् सरल रेखां संधाय तावत् तिरश्चिह्नः वक्ररेखा मार्गः क्रियते। असौ शीतरश्मिः चन्द्रमानस्य पथः तावत् मार्गं भवति। एवमेव तत्र रविबिम्ब केन्द्रात् रविचन्द्रयोः बिम्बमानैक्यार्थेन एकम् अन्यं वृत्तं निर्मातव्यः। तत्र यस्मिन् मार्गेण गच्छन् चन्द्रः रविबिम्बं स्पृशति तन्मार्गः तद्वृत्तं नाम मानैक्यार्धवृत्तं यदा प्रविशति अपैति वा अर्थात निर्गच्छति तत्काल एव स्पर्श मोक्षौ सूर्यग्रहणस्य स्पर्श मोक्षौ भवेताम्। अत्र इष्टकालिक स्थानतः नाम लंबेन चंद्रमार्गे दत्तबिन्दुतः चंद्रबिंबार्थेन उत्पन्नं पूर्णवृत्तम् अर्थात सूर्यबिंबगतं भवति। तद इष्टे क्षणे तत्र तत्कालिक ग्रासः स्यात्। एवं विधया परिलेखं लिखित्वा शेषं तावच्छेद्यकं चन्द्रग्रहणादि प्रभृति विषयेभ्यः एतस्य ज्ञानम् अस्माभिः करणीयम्। इदानीं तावत् सम्मीलन उन्मीलनस्य प्रकारस्य अङ्कनं मन्ये तावत् भास्करेणापि सम्यक्तया कृतमस्ति। यदि तत्र निमीलन उन्मीलन इष्टग्रास परिलेखस्य अध्ययनं क्रियते तत्र किं भवति केन्द्राद् भुजं स्वे बलनस्य सूत्रे शरं भुजाग्रात् श्रवणं च केन्द्रात् प्रसार्य कोटे श्रुतियोग चिह्नाद् वृत्ते कृते ग्राहक खण्डकेन सम्मीलनोन्मीलन केष्ट कालं ग्रासश्च विद्या यदि वान्यथा। एवं अत्र प्रतिपादितं वर्तते तस्य व्याख्या अपि अस्माभिः दृश्यते यत् स्वबलनस्य अर्थात् सम्मीलन कालो बलनम् आनीय ततः प्राक्चिह्नतः प्रत्यक् दत्त्वा तत् सूत्रेणां केन्द्रान्तर बलनाग्रगां रेखां कृत्वा तस्यां रेखायां तावत् केन्द्रात् पूर्वतो भुजोदयः किं भवति भुजाग्रात् तत्काल सरप्रमाणं शलाकां कर्णमित्वां च प्रसार्य तावत् शलाकाग्रयोः श्रुतिचिह्नात् ग्राहक खण्डेन अर्थात् ग्राहार्थकेन कृते वृत्ते सम्मीलनोन्मीलन इष्टकालग्रासश्च तावत् ज्ञातव्यः। एवं उन्मीलन बलनं पश्चिमतो दत्त्वा उन्मीलनस्थानं ज्ञेयम्। एवमेव तत्काल बलनम् इष्टवशेन प्राक् पश्चिमतो वा दत्त्वा उक्तवद् इष्टकालिक ग्रासोऽपि ज्ञेयः।
अथ स्वमार्गेण गच्छतो ग्राहक मध्यस्य चंद्र मध्यस्य च जत्र मार्गः मानान्तरार्ध तुल्यः कर्णो भवति तत्र स्थे तस्मिन् ग्राहके सम्मेलन उन्मीलनं च जत्र निष्पद्य उत्पद्यते ततो बिम्बान्तरार्धेन वृत्तं विलेख्य ते स्थाने ज्ञातव्ये एवं तत्र स्वरूपं भवति। इदानीं खग्रासस्य परिचर्चा सूर्य ग्रहण से यदि क्रियते चेत् पश्यन्तु कीदृशम् आलेख चित्रम् अत्र वर्तते। यथा सूर्यबिम्बं कुत्र वर्तते, चंद्रबिम्बं च कुत्र वर्तते, स्पर्शे चंद्रस्य स्थितिः कीदृशी वर्तते, तत्र विक्षेप वृत्तं कथं भवति, एवं पूर्णग्रासे चंद्रस्य स्पर्शः मोक्षश्च कथं भवति, एवमेव चंद्रग्रहणेऽपि भवतां पुरस्तात् तावत् दृश्यते तस्य घट्यादिकं मानम् अपि प्रदर्शितं वर्तते। यथा दिक् निर्धारणम् अपि कृतं वर्तते। सौम्य दिक् यम दिक् वा तद्वशादेव अस्माभिः एतादृशानां परिलेखानां निर्माणं कर्तुं शक्यते। एवं च सारल्येन परिलेख निर्माणवशात् अस्माभिः एतस्य ज्ञानं कर्तुं शक्यते। यतोहि मया पूर्वमेव उक्तं यत् परिलेख ज्ञानं विना ग्रहणस्य स्पर्शः कुतो भवति। यतोहि ग्रहणं तु आकाशे संजायते, अस्माभिः भूमौ एतस्य ग्रहगणितमाध्यमेन आनयनं क्रियते। परञ्च यथा भित्तौ आचार्येण प्रकल्पिता वर्तते यत् भित्तौ चिह्नादिकं दत्त्वा तस्य आनयनं कर्तव्यं। कथमिति उपरि भागो तत्र सौम्यं परिकल्प्य नीचे भागं तावत् जाम्य परिकल्प्य कथं धरातले, यतोहि आकाशस्य स्थितिः यदि धरातले अस्माभिः प्रस्तूयते तर्हि तत् विपरीता स्थितिः भवति। यतोहि धरातले यत् पूर्वं भवति तत्र यदि आकाशे संयोजनं क्रियते चेत् स तु प्रतीचि भवति। अनयोः भेदवशादेव आचार्येण उक्तं यत् गणिते न कापि त्रुटिः भवेत्, न कापि विप्रतिपत्ति भवेत्। यतोहि इदं यद् ग्रहणं भवति स तु दृग्योग्यं भवति। सर्वदा अस्माभिः अक्षणात् यत् किमपि प्रतीयते, गणितेन यत् किमपि मानम् आगच्छति तस्यैव स्थिति संदर्शनम् अस्माभिः तत्र कर्तुं शक्यते, क्रियते। यदि च स्पर्श मोक्ष दिग्ज्ञाने कुत्रापि भ्रमः त्रुटिः वा संजायते तर्हि यथा उक्तम् अस्माकं ज्योतिषगणितस्य विषये यत् प्रत्यक्षं ज्योतिषं शास्त्रं चन्द्रार्कौ यत्र साक्षिणौ तर्हि प्रश्नचिह्नोऽपि लगति जायते वा। एवं अस्य शास्त्रस्य प्रत्यक्षत्वं कथम् अधिगम्यते, कथं वा भवितुं शक्नोति। यदि स्पर्शः दक्षिणतो भवति अस्माभिः प्राक्तः भवति अस्माभिः प्रत्यक्ष दिशः आरभ्य तस्य गणना क्रियते। अनयोः भेदयोः वशात् तावत् गणिते न कापि त्रुटिः भवेत्, न कापि विप्रतिपत्तिः भवेत्। एतस्य कृते भूमौ पूर्वं तावत् आलेखस्य सम्यक्तया ग्रहणस्य आलेख निर्माणं कृत्वा घट्यादिकं मानं सन्धार्य तद्वशादेव अस्माभिः एतस्य संसाधनं करणीयम्। यतोहि यथा चित्रमाध्यमेन भवतां पुरस्तात् मया उपस्थापितम् अस्ति यत् पूर्णग्रासे सूर्यस्य स्वरूपं कथं भवति, एवमेव तत्र दिग्ज्ञानं परिकल्प्य एव सम्मीलनकालवशात् उन्मीलनकालवशात् स्थित्यर्थ विमर्दार्थवशाच्च किं किम् अन्तरं तत्र भवति इति एतादृशानां बहूनां विषयाणां ज्ञानम् अस्माभिः अत्र कर्तुं शक्यते। एवं अत्र यदि अस्य सारांशिका विचार्यते परिलेखनां पाठस्य कीदृशी तत्र सारांशिका प्रतिपादिता वर्तते। कथं च एतस्य सारांशस्मापि अधिगन्तुं शक्यते चेत् किं भवति। रविचन्द्रयोः परिलेखौ तु ग्राह्यग्राहकबिम्बसरबलं प्रतिघटिस्फुटान्तराण्येतान्योपकरणादिना तावत् विरच्यते। अर्थात इतस्य निर्माणं ग्राह्यग्राहकबिम्बवशात् सरवशात् बलनवशात् तत्र स्थित्यर्थ विमर्दार्थवशात् एव भवति। अतः उपकरणभूतानां तादृशानां ज्ञानं प्राथम्येन अस्माभिः करणीयम्। यदि एतस्य ज्ञानम् अस्माभिः न क्रियते, स्पर्शमोक्षयोः संसाधनं वा न क्रियते चेत् एतस्य सम्यक्तया ज्ञानम् अस्माभिः परिलेखस्य निर्माणं वा कदापि न कर्तुं शक्यते। तत्र चन्द्रग्रहणे परिलेख केन्द्रे भूभायां स्थितिः, सूर्यग्रहणे परिलेख केन्द्रे सूर्यस्य स्थितिः
अवश्यमेव तत्र ज्ञातव्यम्। पाठस्यास्य अध्ययनात् किं तावत् प्राप्यते? परिलेख निर्माणे सहायकभूत तत्त्वानां ज्ञानमत्र भवतीति। एवमेव अत्र पाठस्यास्य अध्ययनात् अवलोकनेन इदम् अवसीयते यत् चन्द्रग्रहण प्रयुक्त विरुद्ध दिशः तावत् चन्द्रसरो रविग्रहे यथागतं दिक् अंकयते तथैव अत्रापि प्रतिपादितं वर्तते। स्फुटान्तराणि च चन्द्रग्रहणे परिलेख प्राक्चिह्नात् तथा च सूर्यग्रहणे प्रतीचिचिह्नाद् तावत् पूर्वम् अंकयेत्। अन्यत् शेषं परिलेखांकनं च चन्द्रग्रहणे यादृशं भवति तद्वदेव कर्तव्यम्। अत्र तावत् परिलेख निर्माण संबंधित बहुनां विषयाणां परिचर्चा पाठ्येऽस्मिन् प्रतिपादिता वर्तते, समाहिता च वर्तते। एतस्य ज्ञानं सारल्येनस्मिन् पाठ्येऽस्माभिः कर्तुं शक्यते। तावत् अस्य पाठस्य अत्रैव परिपूर्तिः भवतीति, अतः अत्रैव मया विरम्यते। जयतु भारतं, जयतु संस्कृतम्।